धृतपाशाङ्कुशपुष्पबाणचापा अणिमादिभिरावृतां मयूखैः अहमित्येव विभावये भवानी। ध्यायेत् पद्मासनस्थां विकसितवदनां पद्मपत्रायताक्षीं हेमाभां पीतवस्त्रां करकलितलसद्धेमपद्मां वराङ्गीं सर्वालङ्कारयुक्तां सततमभयदां भक्तनम्रां भवानी श्रीविद्यां शान्तमूर्तिं सकलसुरनुतां सर्वसम्पत्प्रदात्री। श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिदग्निकुण्डसम्भूता देवकार्यसमुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपाषाढ्या क्रोधाकाराङ्कुशोज्ज्वला मनोरूपेक्षुकोदण्डा पञ्चतन्मात्रसायका निजारुणप्रभापूरमज्जद्ब्रह्माण्डमण्डला चम्पकाशोकपुन्नागसौगन्धिकलसत्कचा कुरुविन्दमणिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजदलिकस्थलशोभिता मुखचन्द्रकळङ्काभा मृगनाभिविशेषका वदनस्मरमाङ्गल्या गृहतोरणचिल्लिका वक्त्रलक्ष्मी परिवाह चलन्मीनाभलोचना नवचम्पकपुष्पाभा नासादण्डविराजिता ताराकान्तितिरस्कारि नासाभरणभासुरा कदम्बमञ्जरी क्लुप्तकर्णपूरमनोहरा ताटङ्कयुगळीभूततपनोडुपमण्डला पद्मरागशिलातस्य परिभाविकपोलभूः नवविद्रुमबिम्बश्रीण्यकारिरदनच्छदा शुद्धविद्याङ्कुराकारा द्विजपङ्क्तिद्वयोज्ज्वला कर्पूरवीटिकामोदा समाकर्षद्दिगन्तरा निजसल्लापमाधुर्या विनिर्भक्षितकच्छपी मन्दस्मितप्रभापूरा मज्जत्कामेशमानसा अनाकलितसादृश्या चुबुकश्रीविराजिता कामेशबद्धमाङ्गल्या सूत्रशोभितकन्धरा कनकाङ्गदकेयूरा कमनीयभुजान्विता रत्नग्रैवेयचिन्ताकलोलमुक्ताफलान्विता कामेश्वर प्रेमरत्नामणिप्रतिपणस्तनी नाभ्यालवालरोमाली लताफलकुचद्वयी लक्ष्यरोमलताधारा तासमुन्नेयमध्यमा स्तनभारदलन्मध्या पट्टबन्धवलित्रया अरुणारुणकौसुम्भा वस्त्रभास्वत्कटीतटी रत्नकिङ्किणिकारम्यरसनादामभूषिता कामेशज्ञातसौभाग्यमाधवोरुद्वयान्विता माणिक्यमकुटाकारा जानुद्वयविराजिता इन्द्रगोपपरिक्षिप्ता स्मरतूणाभजङ्घिका गूढगुल्फा कूर्मपृष्ठा जयिष्णुप्रपदान्विता नखदीधितिसञ्छन्ना नमज्जनतमोगुणा पदद्वया प्रभाजाला पराकृतसरोरुहा सिञ्जानमणिमञ्जीरमण्डितश्रीपदाम्बुजा मराळी मन्दगमना महालावण्यसेवदिः सर्वारुणानवद्याङ्गी सर्वभरणभूषिता शिवा कामेश्वराङ्कस्था शिवस्वाधीनवल्लभा सुमेरुमध्यशृङ्गस्था श्रीमन्नगरनायिका चिन्तामणिगृहान्तस्था पञ्चब्रह्मासनस्थिता महापद्माटवी संस्था कदम्बवनवासिनी सुधासागरमध्यस्था कामाक्षी कामदायिनी देवर्षिगणसङ्घाता स्तूयमानात्मवैभवा भण्डासुरवधोद्युक्ता शक्तिसेना समन्विता सम्पत्करी समारूढ सिन्धुरव्रजसेविता। अश्वरूढाधिष्ठिता स्वकोटिकोटिभिरावृता। चक्रराजरथारूढः सर्वायुधपरिष्कृता। गेयचक्ररथारूढ मन्त्रिणी परिसेविता। गिरिचक्ररथारूढदण्डनाथा पुरस्कृता। ज्वालामालिनी काक्षिप्ता वह्निप्राकारमध्यगा। भण्डसैन्यवधोद्युक्ता शक्तिविक्रमहर्षिता। नित्या पराक्रमाटोपनिरीक्षणसमत्सुका। भण्डपुत्रवधोद्युक्ता बाला विक्रमनन्दिता। मन्त्रिण्यम्बा विरचिता विषङ्गवधतोषिता। विशुक्रपाणहरणा वाराही वीर्यनन्दिता। कामेश्वरमुखालोककल्पितश्रीगणेश्वरा। महागणेशनिर्भिन्न विघ्नयन्त्रप्रहर्षिता। भण्डासुरेन्द्रनिर्मुक्त शस्त्रप्रत्यस्त्रवर्षिणी। कराङ्गुलिनखोत्पन्न नारायणदशाकृतिः। महापाशुपतास्त्राग्नि निर्दग्धासुरसैनिका। कामेश्वरास्त्रनिर्दग्ध सभण्डासुरशून्यका। ब्रह्मोपेन्द्रमहेन्द्रादिदेवसंस्तुतवैभवा। हरनेत्राग्निसन्दग्धा कामसञ्जीवनौषधिः। श्रीमद्वाग्भवकूटैकस्वरूपमुखपङ्कजा। कण्ठादः मध्यकूटस्वरूपिणी। शक्तिकूटैकतापन्ना कट्यधोभागधारिणी। मूलमन्त्रात्मिका मूलकूटत्रयकलेवरा। कुलामृतैकरसिका कुलसङ्केतपालिनी। कुलाङ्गना कुलान्तस्था कौलिनी कुलयोगिनी। अकुला समयान्तस्था समयाचारतत्परा। मूलाधारैकनिलया ब्रह्मग्रन्थिविभेदिनी। मणिपूरान्तरुदिता विष्णुग्रन्थिविभेदिनी। अज्ञाचक्रान्तरालस्था रुद्रग्रन्थिविभेदिनी। सहस्राराम्बुजारूढा सुधासाराभिवर्षिणी। तटिल्लता समरुचिः षट्चक्रोपरि संस्थिता। महाशक्तिः कुण्डलिनी विसतन्तुतनीयसी। भवानी भावनागम्या भवारण्यकुठारिका। भद्रप्रिया भद्रमूर्तिर्भक्तसौभाग्यदायिनी। भक्तप्रिया भक्तिगम्या भक्तिवस्या भयापहा। साम्भवी शारदाराध्या सर्वाणि शर्मदायिनी। साङ्करी श्रीकरी साध्वी शरच्चन्द्रनिभानना। सातोदरी शान्तिमती निराधारा निरञ्जना। निर्लेपा निर्मला नित्या निराकारा निराकुला। निर्गुणा निष्कला शान्ता निष्कामा निरुपप्लवा। नित्यमुक्ता निर्विकारा निष्प्रपञ्चा निराश्रया। नित्यशुद्धा नित्यबुद्धा निरवद्या निरन्तरा। निष्कारणा निष्कलङ्का निरुपाधिर्निरीश्वरा। निरागारागमधनी निर्मदा मदनासिनी। निश्चिन्ता निरहङ्कारा निर्मोहा मोहनासिनी। निर्ममा ममताहन्त्री निष्पापा पापनासिनी। निष्क्रोधा क्रोधशमनी निर्लोभा लोभनाशिनी। निःसंशया संशयज्ञी निर्भवा भवनाशिनी। निर्विकल्पा निराबाधा निर्भेदा भेदनाशिनी। निर्नाशा मृत्युमथनी निष्क्रिया निष्परिग्रहा। निस्तुला नीलचिकुरा निरपाया निरत्यया। दुर्लभा दुर्लमा दुर्गा दुःखहन्त्री सुखप्रदा। दुष्टदूरा दुराचारा शमनी दोषवज्जिता। सर्वज्ञा सान्द्रकरुणा समानाधिकवज्जिता। सर्वशक्तिमयी सर्वमङ्गला सद्गतिप्रदा। सर्वेश्वरी सर्वमयी सर्वमन्त्रस्वरूपिणी। सर्वयन्त्रात्मिका सर्वतन्त्ररूपा मनोन्मनी। महेश्वरी महादेवी महालक्ष्मीर्मृडप्रिया। महापातकनाशिनी। महामाया महासत्त्वा महाशक्तिर्महारतिः। महाभोगा महास्वर्या महावीर्या महाबला। महाबुद्धिर्महासिद्धिर्महायोगेश्वरेश्वरी। महातन्त्रा महामन्त्रा महायन्त्रा महासना। महायागक्रमाराध्या महाभैरवपूजिता। महेश्वरा महाकल्प महाताण्डवसाक्षिणी। महाकामेश महिषी महात्रिपुरसुन्दरी। चतुष्षष्ठुपचाराढ्या चतुष्षष्टिकलामयी। महाचतुष्षष्टिकोटियोगिनी गणसेविता। मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यगा। चारुरूपा चारुहासा चारुचन्द्रकलाधरा। चराचर जगन्नाथा चक्रराजनिकेतना। पार्वती पद्मनयना पद्मरागसमप्रभा। पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी। चिन्मयी परमानन्दा विज्ञानघनरूपिणी। ध्यानध्यातृध्येयरूपा धर्माधर्मविवर्जिता। विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका। सुप्ता प्राज्ञात्मिका तुर्या सर्वावस्था विवर्जिता। सृष्टिकर्त्री ब्रह्मरूपा गोप्त्री गोविन्दरूपिणी। संहारिणी रुद्ररूपा तिरोधानकरीश्वरी। सदाशिवानुग्रहदा पञ्चकृत्यपरायणा। भानुमण्डलमध्यस्था भैरवी भगमालिनी। पद्मासना भगवती पद्मनाभसहोदरी। उन्मेषनिमिषोत्पन्ना विपन्नभुवनावलिः। सहस्रशीर्षवदना सहस्राक्षी सहस्रपात्। आब्रह्मकीटजननी वर्णाश्रमविधायिनी। निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा। श्रुतिसीमन्तसिन्दूरीकृतपादाब्जधूलिका। सकलागमसन्दोहा सूक्तिसम्पुटमौक्तिका। पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी। अम्बिकानादिनिधना हरिब्रह्मेन्द्रसेविता। नारायणी नादरूपा नामरूपविवर्जिता। ह्रीङ्कारी ह्रीमती हृद्या हेयोपादेयवर्जिता। राजराजाचिता राज्ञी रम्या राजीवलोचना। रञ्जनी रमणी रस्या रणत्किङ्किणिमेखला। रमा राकेन्दुवदना रतिरूपा रतिप्रिया। रक्षाकराक्षसग्नी रामा रमणलम्पटा। काम्या कामकलारूपा कदम्बकुसुमप्रिया। कल्याणी जगति कन्दा करुणारससागरा। कलावती कलापाला कान्ता कादम्बरी प्रिया। वरदा वामनयना वारुणी मदविह्वला। विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी। विधात्री वेदजननी विष्णुमाया विलासिनी। क्षेत्रस्वरूपा क्षेत्रेशी क्षेत्रक्षेत्रज्ञपालिनी। क्षयवृद्धिविनिर्मुक्ता क्षेत्रपालसमर्चिता। विजया विमला वन्द्या वन्दारुजनवत्सला। वाग्वादिनी वामकेशी वह्निमण्डलवासिनी। भक्तिमत्कल्पलतिका पशुपाशविमोचनी। संहृता शेषपाषण्डा सदाचारप्रवर्तिका। तापत्रयाग्निसन्तप्ता समाह्लादनचन्द्रिका। तरुणी तापसाराध्या तनुमध्या तमोपहा। चितिस्तप्तदलक्ष्यार्था चिदेकरसरूपिणी। स्वात्मानन्दलवीभूता ब्रह्माद्यानन्दसन्ततिः। परा प्रत्यक्षितिरूपा पश्यन्ती परदेवता। मध्यमा वैखरी रूपा भक्तमानसहंसिका। कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता। पूजिता। शृङ्गाररससम्पूर्णा जया जालन्धरस्थिता। ओड्याणपीठनिलया बिन्दुमण्डलवासिनी। रहो यागक्रमाराध्या रहस्तर्पणतर्पिता। सत्यः प्रसादिनी विश्वसाक्षिणी साक्षिवर्जिता। षडङ्गदेवतायुक्ता षाड्गुण्यपरिपूरिता। नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी। नित्या षोडशिकारूपा श्रीकण्ठार्थशरीरिणी। प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी। मूलप्रकृतिरव्यक्ता व्यक्ताव्यक्तस्वरूपिणी। व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी। महाकामेशनयना कुमुदाह्लादकौमुदी। भक्तहाततमोभेद भानुमद्भानुसन्ततिः। शिवदूती शिवाराध्या शिवमूर्तिः शिवङ्करी। शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। चिच्छक्तिश्चेतनारूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृतिः सन्ध्या द्विजवृन्दनिषेविता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निःसीममहिमा नित्ययौवनमदशालिनी। मदघूर्णितरक्ताक्षी मदपाटलगण्डभूः। चन्दनद्रवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौलमार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिः पुष्टिर्मतिर्मृतिः। शान्तिः स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी सुप्रुः शोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धिचक्रनिलया रक्तवर्णा त्रिलोचना। खट्वाङ्गादिप्रहरणा वदनैकसमन्विता। पायसान्नप्रिया त्वक्स्था पशुलोकभयङ्करी। अमृतादिमहाशक्तिसंवृता डाकिनीश्वरी। अनाहताब्जनिलया श्यामाभावदनद्वया। दंष्ट्रोज्ज्वलाक्षमालादिधरा रुधिरसंस्थिता। कालरात्र्यादिशक्त्यौघवृता स्निग्धौदनप्रिया। महावीरेन्द्रवरदा राकिण्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रयसंयुता। वज्रादिकायुधोपेता डामर्यादिभिरावृता। रक्तवर्णा मांसनिष्ठा गुणान्नप्रीतमानसा। समस्तभक्तसुखदा लाकिन्यम्बा स्वरूपिणी। स्वाधिष्ठानाम्बुजगता चतुर्वक्त्रमनोहरा। शूलाद्यायुधसम्पन्ना पीतवर्णातिगर्विता। मेदोनिष्ठा मधुप्रीता बन्धिन्यादिसमन्विता। दध्यन्नासक्तहृदया काकिनी रूपधारिणी। मूलाधाराम्बुजारूढा पञ्चवक्त्रास्थिसंस्थिता। अङ्कुशादिप्रहरणा वरदादिनिषेविता। मुक्तौदनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मच्छा संस्था हंसवती मुख्यशक्तिसमन्विता। हरिद्रान्नैकरसिका हाकिनी रूपधारिणी। सहस्रदलपद्मस्था सर्ववर्णोपशोभिता। सर्वायुधधरा शुक्लसंस्थिता सर्वतोमुखी। सर्वौदनप्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधामतिर्मेधा श्रुतिस्मृतिः। स्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलाभ्या पुण्यश्रवणकीर्तना। पुलोमचाचिता बन्धमोचने बर्परालका। विमर्शरूपिणी विद्या वियदादिजगत्प्रसूः। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्त्यरूपा कलिकल्मषनाशिनी। कात्यायनी कालहन्त्री कमलाक्षनिषेविता। ताम्बूलपूरितमुखी दाडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तनिधे नियन्त्री निखिलेश्वरी। मैत्र्यादिवासनालभ्या महाप्रलयसाक्षिणी। पराशक्तिः परानिष्ठा प्रज्ञानघनरूपिणी। माध्वी पानालसामत्ता मातृकावर्णरूपिणी। महाकैलासनिलया मृणालमृदुदोर्लता। महनीया दयामूर्तिर्महासाम्राज्यशालिनी। आत्मविद्या महाविद्या श्रीविद्या कामसेविता। श्रीषोडशाक्षरी विद्या त्रिकूटा कामकोटिका। कटाक्षकिङ्करी भूतकमलाकोटिसेविता। शिरस्थिता चन्द्रनिभा भालस्थेन्द्रधनुप्रभा। हृदयस्था रविप्रख्या त्रिकोणान्तरदीपिका। दाक्षायणी दैत्यहन्त्री दक्षयज्ञविनाशिनी। दरान्दोलितदीर्घाक्षी दरहासोज्ज्वलन्मुखी। गुरुमूर्तिर्गुणनिधिर्गोमाता गुहजिन्मभूः। देवेशी दण्डनीतिस्था दहराकाशरूपिणी। प्रतिप्रन्मुख्यराकान्तातिथिमण्डलपूजिता। कलात्मिका कलानाथा काव्यालापविनोदिनी। सचामररमावाणी सव्यदक्षिणसेविता। आदिशक्तिरमेयात्मा परमा पावनाकृतिः। अनेककोटिब्रह्माण्ड जननी दिव्यविग्रहा। क्लीङ्कारी केवला गुह्या कैवल्यपददायिनी। त्रिपुरा त्रिजगद्वन्द्वा त्रिमूर्तिश्रीदशेश्वरी। त्र्यक्षरी दिव्यगन्धाढ्या सिन्दूरतिलकाञ्चिता। उमा शैलेन्द्रतनया गौरी गन्धर्वसेविता। विश्वगर्भा स्वर्णगर्भा वरदा वागधीश्वरी। ध्यानगम्या परिच्छेद्या ज्ञानदा ज्ञानविग्रहा। सर्ववेदान्तसंवेद्या सत्यानन्दस्वरूपिणी। लोपामुद्राचिता लीला क्लुप्तब्रह्माण्डमण्डला। अदृश्यादृश्यरहिता विज्ञात्री वेद्यवच्चिता। योगिनी योगदा योग्या योगानन्दा युगन्धरा। इच्छाशक्तिज्ञानशक्ति क्रियाशक्तिस्वरूपिणी। सर्वाधारा सुप्रतिष्ठा सदसद्रूपधारिणी। अष्टमूर्तिरजा जैत्री लोकयात्राविधायिनी। एकाकिनी भूमरूपा निद्वैता द्वैतवज्जिता। अन्नदा वसुधा वृद्धा ब्रह्मात्मैकस्वरूपिणी। बृहती ब्राह्मणी ब्राह्मी ब्रह्मानन्दा बलिप्रिया। भाषारूपा बृहत्सेना भावा भावविवर्जिता। सुखाराध्या शुभकरी शोभना सुलभा गतिः। राजराजेश्वरी राज्यदायिनी राज्यवल्लभा। राजत्कृपा राजपीठनिवेशितनिजाश्रिता। राज्यलक्ष्मी कोसनाथा चतुरङ्गबलेश्वरी। साम्राज्यदायिनी सत्यसन्धा सागरमेखला। दीक्षिता दैत्यशमनी सर्वलोकवशङ्करी। सर्वार्थदात्री सावित्री सच्चिदानन्दरूपिणी। देशकाला परिच्छिन्ना सर्वगा सर्वमोहिनी। सरस्वती शास्त्रमयी गुहाम्बा गुह्यरूपिणी। सर्वोपाधिविनिर्मुक्ता सदाशिवपतिव्रता। सम्प्रदायेश्वरी साध्वी गुरुमण्डलरूपिणी। कुलोत्तीर्णा भगाराध्या माया मधुमती मही। गुणाम्बा गुह्यकाराध्या कोमलाङ्गी गुरुप्रिया। स्वतन्त्रा सर्वतन्त्रेशी दक्षिणामूर्तिरूपिणी। सनकादिसमाराध्या शिवज्ञानप्रदायिनी। चित्कलानन्दकलिका प्रेमरूपा प्रियङ्करी। नामपारायणप्रीता नन्दिविद्यानटेश्वरी। मिथ्या जगदधिष्ठाना मुक्तिदा मुक्तिरूपिणी। लास्यप्रिया लयकरी लज्जारम्भादिवन्दिता। भवदा वसुधा वृष्टिः पापारण्यदवानला। दौर्भाग्यतूलवातूला जराध्वान्तरविप्रभा। भाग्याब्धिचन्द्रिका भक्तचित्तकेकिघनाघना। रोगपर्वतदम्भोलिर्मृत्युदारुकुठारिका। महेश्वरी महाकाली महाग्रासा महासना। अपर्णा चण्डिका चण्डमुण्डासुरनिषूदिनी। क्षराक्षरात्मिका सर्वलोकेशी विश्वधारिणी। त्रिवर्गदात्री सुभगा त्र्यम्बका त्रिगुणात्मिका। स्वर्गापवर्गदा शुद्धा जपा पुष्पनिभाकृतिः। ओजोवती द्युतिधरा यज्ञरूपा प्रियव्रता। दुराराध्या दुराधर्षा पाटली कुसुमप्रिया। महती मेरुनिलया मन्दारकुसुमप्रिया। वीराराध्या विराट्रूपा विरजा विश्वतोमुखी। प्रत्यग्रूपा पराकाशा प्राणदा प्राणरूपिणी। मार्ताण्डभैरवाराध्या मन्त्रिणीन्यस्थराज्यधूः। त्रिपुरेशी जयत्सेना निस्त्रैगुण्या परापरा। सत्यज्ञानानन्दरूपा सामरस्य परायणा। कपर्दिनी कलामाला कामधुक्कामरूपिणी। कलानिधिः काव्यकला रसज्ञा रससेवदिः। पुष्टा पुरातना पूज्या पुष्करा पुष्करेक्षणा। परञ्ज्योतिः परन्धामा परमाणुः परात्परा। पासहस्ता पासहन्त्री परमन्त्रविभेदिनी। मूर्ता मूर्ता नित्यतृप्ता मुनिमानसहंसिका। सत्यव्रता सत्यरूपा सर्वान्तर्यामिणी सती। ब्रह्माणी ब्रह्मजननी बहुरूपा बुधाचिता। प्रसवित्री प्रचण्डाज्ञा प्रतिष्ठा प्रकटाकृतिः। प्राणेश्वरी प्राणदात्री पञ्चाशत्पीठरूपिणी। विशृङ्खला विवक्तस्था वीरमाता वियत्प्रसूः। मुकुन्दा मुक्तिनिलया मूलविग्रहरूपिणी। भावज्ञा भवरोगग्नी भवचक्रप्रवर्तिनी। छन्दः सारा शास्त्रसारा मन्त्रसारा तलोदरी। उदारकीर्तिरुत्तामवैभवा वर्णरूपिणी। जन्ममृत्युजरातप्तजनविश्रान्तिदायिनी। सर्वोपनिषदुद्घुष्टा शान्त्यतीतकलात्मिका। गम्भीरा गगनान्तस्था गर्विता गानलोलुपा। कल्पनारहिता काष्ठा कान्ता कान्तार्थविग्रहा। कार्यकारणनिर्मुक्ता कामकेळितरङ्गिता। कनत्कनकताटङ्का लीला विग्रहधारिणी। अजाक्षयविनिर्मुक्ता मुग्धा क्षिप्रप्रसादिनी। अन्तर्मुखसमाराध्या बहिर्मुखसुदुर्लभा। त्रयी त्रिवर्गनिलया त्रिस्था त्रिपुरमालिनी। निरामया निरालम्बा स्वात्मा रामा सुधाश्रुतिः। संसारपङ्कनिर्मग्ना समुद्धरणपण्डिता। यज्ञप्रिया यज्ञकर्त्री यजमानस्वरूपिणी। धर्माधाराधनाध्यक्षा धनाधान्यविवर्धिनी। विप्रप्रिया विप्ररूपा विश्वभ्रमणकारिणी। विश्वग्रासा विद्रुमाभा वैष्णवी विष्णुरूपिणी। अयोनिर्योनिनिलया कूटस्था कुलरूपिणी। वीरगोष्ठी प्रिया वीरा नैष्कर्म्यानादरूपिणी। बैन्दवासना। तत्त्वाधिका तत्त्वमयी तत्त्वमर्थस्वरूपिणी। सामगानप्रिया सौम्या सदाशिवकुटुम्बिनी। संव्यापसव्यमार्गस्था सर्वापद्विनिवारिणी। स्वस्था स्वभावमधुरा धीरा धीरसमर्चिता। चैतन्याख्यसमाराध्या चैतन्यकुसुमप्रिया। सदोदिता सदा तुष्टा तरुणादित्यपाटला। दक्षिणा दक्षिणाराध्या दरस्मेरमुखाम्बुजा। कौलिनी केवलानघ्या कैवल्यपददायिनी। स्तोत्रप्रिया स्तुतिमती श्रुतिसंस्तुतवैभवा। मनस्विनी मानवती महेशी मङ्गलाकृतिः। विश्वमाता जगद्धात्री विशालाक्षी वीरिणी। प्रगल्भा परमोदारा परमोदा मनोमयी। व्योमकेशी विमानस्था वज्रिणी वामकेश्वरी। पञ्चयज्ञप्रिया पञ्चप्रेतमञ्चाधिशायिनी। पञ्चमी पञ्चभूतेशी पञ्चसङ्ख्योपचारिणी। शाश्वती शाश्वतैश्वर्या शर्मदा शम्भुमोहिनी। धराधरसुता धन्या धर्मिणी धर्मवर्धिनी। लोकातीता गुणातीता सर्वातीता शमात्मिका। बन्धूककुसुमप्रख्या बाला लीला विनोदिनी। सुमङ्गले सुखकरी सुवेशाद्या सुवासिनी। सुवासिन्यज्जनप्रीता शोभना शुद्धमानसा। बिन्दुतर्पणसन्तुष्टा पूर्वजा त्रिपुराम्बिका। दशमुद्रा समाराध्या त्रिपुरा श्रीवशङ्करी। ज्ञानमुद्रा ज्ञानगम्या ज्ञानज्ञेयस्वरूपिणी। योनिमुद्रा त्रिखण्डेशी त्रिगुणाम्बा त्रिकोणगा। अनघाद्भुतचारित्रा वाञ्छितार्थप्रदायिनी। अभ्यासातिशयज्ञाता षडध्वातीतरूपिणी। अव्याजकरुणामूर्तिरज्ञानध्वान्तदीपिका। आबालगोपविदिता सर्वानुल्लङ्घ्य शासना। श्रीचक्रराजनिलया श्रीमत्त्रिपुरसुन्दरी। श्रीशिवा शिवशक्त्यैक्यरूपिणी ललिताम्बिका। एवं श्रीललितादेव्या नाम्नां साहस्रकं जगुः। इति श्रीब्रह्माण्डपुराणे उत्तरखण्डे श्रीहयग्रीवागस्त्यसंवादे श्रीललितारहस्यनामस्तोत्रम्। हरि नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्यमहामते। महालक्ष्म्या महादेव्याः भुक्तिमुक्त्यर्थसिद्धये। गार्ग्य उवाच। सनत्कुमारमासीनं द्वादशादित्यसन्निभम्। अपृच्छन्योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिककर्मभ्यो विमुक्तानां हिताय वै। भुक्तिमुक्तिप्रदं जप्यमनुब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः। आस्तिक्यसिद्धये नृणां क्षिप्रधर्मार्थसाधनम्। खिद्यन्ति मानवाः सर्वे धनाभावेन केवलम्। सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता। केन वा ब्रह्मविद्यापि केन मृत्युविनाशिनी। सर्वा संसारभूतैका विद्यानां केन कीर्तिता। प्रत्यक्षसिद्धिदा ब्रह्मन् तामाचक्ष्व दयानिधे। सनत्कुमार उवाच। साधुपृष्टं महाभागा सर्वलोकहितैषिणः। महतामेष धर्मश्च नान्येषामिति मे मतिः। ब्रह्मविष्णुमहादेव महेन्द्रादिमहात्मभिः सम्प्रोक्तं कथयाम्यद्य लक्ष्मीनामसहस्रकम्। यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः। किं पुनस्तज्जपाज्जापे सर्वेष्टार्थानवाप्नुयात्। अस्य श्रीलक्ष्मीदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकर्तमचिक्लीतेन्दिरासुतादयो महात्मानो महर्षयः। अनुष्टुप्छन्दः। विष्णुमायाशक्तिः। महालक्ष्मी परा देवता। श्रीमहालक्ष्मी प्रसादद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे विनियोगः। श्रीमित्यादिषडङ्गन्यासः। ध्यानम्। पद्मनाभप्रियां देवीं पद्माक्षीं पद्मवासिनीं पद्मवक्त्रां पद्महस्तां वन्दे पद्मामहर्निशम्। पूर्णेन्दुवदनां दिव्यरत्नाभरणभूषितां वरदाभयहस्ताढ्यां ध्यायेत्येन्द्रसहोदरीम्। इच्छारूपां भगवतः सच्चिदानन्दरूपिणीं सर्वज्ञां सर्वजननीं विष्णुवक्षस्थलालयां दयालुमनिशं ध्यायेत् सुखसिद्धिस्वरूपिणीं। हरि ओम्। नित्यागतानन्तनित्यानन्दिनी जनरञ्जनी नित्यप्रकाशिनी चैव स्वप्रकाशस्वरूपिणी महालक्ष्मीर्महाकाली महाकन्या सरस्वती भोगवैभवसन्धात्री भक्तानुग्रहकारिणी ईशावास्या महामाया महादेवी महेश्वरी हृल्लेखा परमाशक्तिर्मातृका बीजरूपिणी नित्यानन्दा नित्यबोधा नादिनी जनमोदिनी सत्यप्रत्ययनी चैव स्वप्रकाशात्मरूपिणी त्रिपुरा भैरवी विद्या हंसा वागीश्वरी शिवा वाग्देवी च महारात्रि कालरात्रिस्त्रिलोचना भद्रकाली कराली च महाकाली तिलोत्तमा काली कराळवक्त्रान्ता कामाक्षी कामदा शुभा चण्डिका चण्डरूपेशा चामुण्डा चक्रधारिणी त्रैलोक्यजयिनी देवी त्रैलोक्यविजयोत्तमा सिद्धलक्ष्मी क्रियालक्ष्मीर्मोक्षलक्ष्मी प्रसादिनी उमा भगवती दुर्गा चान्द्री दाक्षायणी शिवा प्रत्यङ्गिराधरा वेला लोकमाता हरिप्रिया पार्वती परमादेवी ब्रह्मविद्याप्रदायिनी अरूपा बहुरूपा च विरूपा विश्वरूपिणी पञ्चभूतात्मिका वाणी पञ्चभूतात्मिका परा काली मा पञ्चिका वाग्मी हवि प्रत्यधिदेवता देवमाता सुरेशाना देवगर्भाम्बिका धृतिः संख्या जाति क्रिया शक्ति प्रकृतिर्मोहिनी मही यज्ञविद्या महाविद्या गृह्यविद्या विभावरी ज्योतिष्मती महामाता सर्वमन्त्रफलप्रदा दारिद्र्यध्वंसिनी देवी हृदयग्रन्थिभेदिनी सहस्रादित्यसङ्कासा चन्द्रिका चन्द्ररूपिणी गायत्री सोमसम्भूतिः सावित्री प्रणवात्मिका शाङ्करी वैष्णवी ब्राह्मी सर्वदेवनमस्कृता सेव्यदुर्गा कुबेराक्षी करवीरनिवासिनी जया च विजया चैव जयन्ती चापराजिता कुब्जिका कालिका शास्त्री वीणा पुस्तकधारिणी सर्वज्ञशक्ति श्रीशक्ति ब्रह्म विष्णु शिवात्मिका इडा पिङ्गलिका मध्य मृणाली तन्तुरूपिणी यज्ञेशानी प्रथा दीक्षा दक्षिणा सर्वमोहिनी अष्टाङ्गयोगिनी देवी निर्बीजध्यानगोचरा। सर्वतीर्थस्थिता शुद्धा सर्वपर्वतवासिनी। वेदशास्त्रप्रभा देवी षडङ्गादिपदक्रमा। शिवा धात्री शुभानन्दा यज्ञकर्मस्वरूपिणी। व्रतिनी मेनका देवी ब्रह्माणी ब्रह्मचारिणी। एकाक्षरपरा तारा भवबन्धविनाशिनी। विश्वम्भराधराधारा निराधाराधिकस्वरा। राका कुहूरमावास्या पूर्णिमानुमतिद्युतिः। सिनीवाली शिवावस्या वैश्यदेवीपि सङ्गिला। पिप्पला च विशालाक्षी रक्षोऽग्नि वृष्टिकारिणी। दुष्टविद्राविणी देवी सर्वोपद्रवनाशिनी। शारदा सरसन्धाना सर्वशस्त्रस्वरूपिणी। युद्धमध्यस्थिता देवी सर्वभूतप्रभञ्जनी। अयुद्धायुद्धरूपा च शान्ता शान्तिस्वरूपिणी। गङ्गा सरस्वती वेणी यमुना नर्मदा पगा। समुद्रवसनावासा ब्रह्माण्डश्रेणिमेखला। पञ्चवक्त्रा दशभुजा शुद्धस्फटिकसन्निभा। रक्ता कृष्णा सीता पीता सर्ववर्णा निरीश्वरी। कालिका चक्रिका देवी सत्या तु वटुका स्थिता। तरुणी वारुणी नारी ज्येष्ठा देवी सुरेश्वरी। विश्वम्भराधरा कर्त्री गणार्गणविभञ्जनी। सन्ध्या रात्रिदिवा ज्योत्स्ना कला काष्ठा निमेषिका। पूर्वी कात्यायनी शुभ्रा संसारान्नवतारिणी। कपिला कीलिका शोका मल्लिका नवमल्लिका। देविका नन्दिका शान्ता भञ्जिका भयभञ्जिका। कौशिकी वैदिकी देवी सौरी रूपाधिकातिभा। दिग्वस्त्रा नववस्त्रा च कन्यका कमलोद्भवा। श्रीसौम्यलक्षणातीतदुर्गा सूत्रप्रबोधिका। श्रद्धा मेधा कृतिः प्रज्ञा धारणा कान्तिरेव च। श्रुतिस्मृतिर्मृतिर्धन्या भूतिरिष्टर्मनीषिणी। विरक्तिर्व्यापिनी माया सर्वमाया प्रभञ्जनी। महेन्द्री मन्त्रिणी सिंही चेन्द्रजालस्वरूपिणी। अवस्थात्रयनिर्मुक्ता गुणत्रयविवर्जिता। ईषणात्रयनिर्मुक्ता सर्वरोगविवर्जिता। योगिध्यानान्तगम्या च योगध्यानपरायणा। त्रयी शिखा विशेषज्ञा वेदान्तज्ञानरूपिणी। भारती कमला भाषा पद्मा पद्मावती कृतिः। गौतमी गोमती गौरी ईशाना हंसवाहनी। नारायणी प्रभाधारा जाह्नवी शङ्करात्मजा। चित्रघण्टा सुनन्दा श्रीर्मानवी मनुसम्भवा। स्तम्भिनी क्षोभिणी मारी भ्रामिणी शत्रुमारिणी। मोहिनी द्वेषिणी वीरा अघोरा रुद्ररूपिणी। रुद्रैकादशिनी पुण्या कल्याणी लाभकारिणी। देवदुर्गा महादुर्गा स्वप्नदुर्गाष्टभैरवी। सूर्यचन्द्राग्निरूपा च ग्रहनक्षत्ररूपिणी। बिन्दुनादकलातीता बिन्दुनादकलात्मिका। दशवायुजयाकारा कला षोडशसंयुता। काश्यपी कमला देवी नादचक्रनिवासिनी। मृडाधारा स्थिरा गुह्या देविका चक्ररूपिणी। अविद्या सार्वरी भुञ्जा जम्भासुरनिबर्हिणी। श्रीकाया श्रीकला शुभ्रा कर्मनिर्मूलकारिणी। आदिलक्ष्मीर्गुणाधारा पञ्चब्रह्मात्मिका परा। श्रुतिब्रह्ममुखावासा सर्वसम्पत्तिरूपिणी। मृतसञ्जीवनी मैत्री कामिनी कामवर्जिता। निर्माणमार्गदा देवी हंसिनी काशिकाक्षमा। सपर्या गुणिनी भिन्ना निर्गुणा खण्डिता शुभा। स्वामिनी वेदिनी सख्या साम्बरी चक्रधारिणी। दण्डिनी मुण्डिनी व्याघ्री शिखिनी सोमसंहतिः। चिन्तामणिश्चिदानन्दा पञ्चबाणप्रबोधिनी। बाणश्रेणिः सहस्राक्षी सहस्रभुजपादुका। सन्ध्यावलिस्त्रिसन्ध्याख्या ब्रह्माण्डमणिभूषणा। वासवी वारुणी सेवा कुलिका मन्त्ररञ्जनी। जितप्राणस्वरूपा च कान्ता काम्यवरप्रदा। मन्त्रब्राह्मणविद्याथा नादरूपा हविष्मती। आथर्वणि श्रुतिः शून्या कल्पनावज्जिता सती। सत्ता जातिः प्रमामेया प्रमितिः प्राणदा गतिः। अवर्णा पञ्चवर्णा च सर्वदा भुवनेश्वरी। त्रैलोक्यमोहिनी विद्या सर्वभद्रीक्षराक्षरा। हिरण्यवर्णा हरिणी सर्वोपद्रवनाशिनी। कैवल्यपदवीरेखा सूर्यमण्डलसंस्थिता। सोममण्डलमध्यस्था वह्निमण्डलसंस्थिता। वायुमण्डलमध्यस्था व्योममण्डलसंस्थिता। चक्रिका चक्रमध्यस्था चक्रमार्गप्रवर्तिनी। कोकिलाकुलचक्रेशा पक्षतिः पङ्क्तिपावनी। सर्वसिद्धान्तमार्गस्था षड्वर्णावरवर्जिता। शररुद्रहराहन्त्री सर्वसंहारकारिणी। पुरुषा पौरुषी तुष्टिः सर्वतन्त्रप्रसूतिका। अर्धनारीश्वरी देवी सर्वविद्याप्रदायिनी। भार्गवी याजुषी विद्या सर्वोपनिषदा स्थिता। व्योमकेशाखिलप्राणा पञ्चकोशविलक्षणा। पञ्चकोशात्मिका प्रत्यक् पञ्चब्रह्मात्मिका शिवा। जगच्चराजनित्री च पञ्चकर्मप्रसूतिका। वाग्देव्याभरणाकारा सर्वकाम्यस्थिता स्थितिः। 18 चतुष्षष्टिपेठिका विद्यया युता। कालिकाकर्षणश्यामा यक्षिणी किन्नरेश्वरी। केतकी मल्लिका शोका वाराही धरणी ध्रुवा। नारसिंही महोग्रास्या भक्तानामार्तिनाशिनी। अन्तर्बला स्थिरा लक्ष्मी जरामरणनाशिनी। श्रीरञ्जिता महाकाया सोमसूर्याग्निलोचना। अदितिदेवमाता च अष्टपुत्राष्टयोगिनी। अष्टप्रकृतिरष्टाष्ट विभ्राजद्विकृताकृतिः। दुर्भिक्षध्वंसिनी देवी सीता सत्या च रुक्मिणी। ख्यातिजा भार्गवी देवी देवयोनिस्तपस्विनी। शाकम्भरी महाशोणा गरुडोपरि संस्थिता। सिंहगा व्याघ्रगा देवी वायुगा च महाद्रिगा। अकारादिक्षकारान्ता सर्वविद्याधिदेवता। मन्त्रव्याख्याननिपुणा ज्योतिःशास्त्रैकलोचना। इडा पिङ्गलिका मध्या सुषुम्ना ग्रन्थिभेदिनी। कालचक्राश्रयोपेता कालचक्रस्वरूपिणी। वैशारदी मतिश्रेष्ठा वरिष्ठा सर्वदीपिका। वैनायकी वरारोहा श्रोणिवेला बहिर्वलिः। जम्भिनी जृम्भिणी जृम्भकारिणी गणकारिका। सरणी चक्रिकानन्ता सर्वव्याधिचिकित्सकी। देवकी देवसङ्काशा वारिधिः करुणाकरा। सर्वरी सर्वसम्पन्ना सर्वपापप्रभञ्जिनी। एकमात्रा द्विमात्रा च त्रिमात्रा च तथा परा। अर्थमात्रा परा सूक्ष्मा सूक्ष्मार्थाथ परा परा। एकवीरा विशेषाख्या षष्ठी देवी मनस्विनी। नैष्कर्म्या निष्कला लोका ज्ञानकर्माधिका गुणा। सबन्ध्वानन्दसन्दोहा व्योमाकारा निरूपिता। गद्यपद्यात्मिका वाणी सर्वालङ्कारसंयुता। साधुबन्धपदन्यासा सर्वौको घटिकावलिः। षट्कर्मा कर्कसाकारा सर्वकर्मविवर्जिता। आदित्यवर्णा चापर्णा कामिनी वररूपिणी। ब्रह्माणी ब्रह्मसन्ताना वेदवागीश्वरी शिवा। पुराणन्यायमीमांसा धर्मशास्त्रागमश्रुता। सत्यो वेदवती सर्वा हंसी विद्याधिदेवता। विश्वेश्वरी जगद्धात्री विश्वनिर्माणकारिणी। वैदिकी वेदरूपा च कालिका कालरूपिणी। नारायणी महादेवी सर्वतत्त्वप्रवर्तिनी। हिरण्यवर्णरूपा च हिरण्यपदसम्भवा। कैवल्यपदवी पुण्या कैवल्यज्ञानलक्षिता। ब्रह्मसम्पत्तिरूपा च ब्रह्मसम्पत्तिकारिणी। वारुणी वारुणाराध्या सर्वकर्मप्रवर्तिनी। एकाक्षरपरायुक्ता सर्वदारिद्र्यभञ्जिनी। पाशाङ्कुशान्विता दिव्या वीणा व्याख्याक्षसूत्रभृत्। एकमूर्तिस्त्रयी मूर्तिर्मधुकैटभभञ्जिनी। साङ्ख्या साङ्ख्यवती ज्वाला ज्वलन्ती कामरूपिणी। जाग्रन्ती सर्वसम्पत्तिः सुषुप्ता स्वेष्टदायिनी। कपालिनी महादंष्ट्रा भ्रुकुटी कुटिलानना। सर्वावासा सुवासा च बृहत्यष्टिश्च सत्वरी। छन्दोगणप्रतिष्ठा च कल्माषी करुणात्मिका। चक्षुष्मती महाघोषा खड्गचर्मधरासनिः। शिल्पवैचित्रविद्योता सर्वतोभद्रवासिनी। अचिन्त्यलक्षणाकारा सूत्रभाष्यनिबन्धना। सर्ववेदार्थसम्पत्तिः सर्वशास्त्रार्थमातृका। अकारादिक्षकारान्त सर्ववर्णकृतस्थला। सर्वलक्ष्मी सदानन्दा सारविद्या सदाशिवा। सर्वज्ञा सर्वशक्तिश्च खेचरी रूपगोच्छ्रिता। अणिमादिगुणोपेता पराकाष्ठा परागतिः। हंसयुक्तविमानस्था हंसारूढा शशिप्रभा। भवानी वासनाशक्तिराकृतिस्थाखिलाखिला। तन्त्रहेतुर्विचित्राङ्गी व्योमगङ्गा विनोदिनी। वर्षा च वार्षिका चैव ऋग्यजुस्सामरूपिणी। महानदी नदी पुण्या गण्यपुण्यगुणक्रिया। समाधिगतलभ्यार्था श्रोतव्या स्वप्रिया गृणा। नामाक्षरपरा देवी उपसर्गनखाञ्चिता। निपातोरुत्वयी जङ्घा मातृका मन्त्ररूपिणी। आसीना च शयाना च तिष्ठन्ती दावनाधिका। लक्ष्यलक्षणयोगाढ्या ताद्रूप्यगणनाकृतिः। सैकरूपा नैकरूपा सेन्दुरूपा तदाकृतिः। समासतद्धिताकारा विभक्तिवचनात्मिका। स्वाहाकारा स्वधाकारा श्रीपत्यर्थाङ्गनन्दिनी। गम्भीरा गहना गुह्या योनिलिङ्गाथधारिणी। शेषवासुकि संसेव्या चपलावरवर्णिनी। कारुण्याकारसम्पत्तिः कीलकृन्मन्त्रकीलिका। शक्तिबीजात्मिका सर्वमन्त्रेष्टाक्षयकामना। आग्नेयी पार्थिवाप्या वायव्या व्योमकेतना। सत्यज्ञानात्मिकानन्दा ब्राह्मी ब्रह्मसनातनी। अविद्या वासना माया प्रकृतिः सर्वमोहिनी। शक्तिधारणशक्तिश्च चिदचिच्छक्तियोगिनी। वक्त्रारुणा महामाया मरीचिर्मदमर्दिनी। विराट् स्वाहा स्वधा शुद्धा निरुपास्तिः सुभक्तिगा। निरूपिताद्वयी विद्या नित्या नित्यस्वरूपिणी। वैराजमार्गसञ्चारा सर्वसप्तथदर्शिनी। जालन्धरी मृडानी च भवानी भवभञ्जनी। त्रैकालिकज्ञानतन्तुस्त्रिकालज्ञानदायिनी। नादातीता स्मृतिः प्रज्ञा धात्रीरूपा त्रिपुष्करा। पराजिता विधानज्ञा विशेषितगुणात्मिका। हिरण्यकेशिनी हेम ब्रह्मसूत्रविचक्षणा। असङ्ख्येयपराद्धान्तस्वरव्यञ्जनवैखरी। मधुजिह्वा मधुमती मधुमासोदया मधुः। माधवी च महाभागा मेघगम्भीरनिस्वना। ब्रह्मविष्णुमहेशादिज्ञातव्यार्थविशेषगा। नाभौ वह्निशिखाकारा ललाटे चन्द्रसन्निभा। भ्रूमध्ये भास्कराकारा सर्वताराकृतिः हृदि। कृत्तिकादिभरण्यन्त नक्षत्रेष्ठचितोदया। ग्रहविद्यात्मिका ज्योतिर्ज्योतिर्विन्मतिजीविका। ब्रह्माण्डगर्भिणी बाला सप्तावरणदेवता। वैराजोत्तमसाम्राज्या कुमारकुशलोदया। बगला भ्रमराम्बा च शिवदूती शिवात्मिका। मेरुविन्ध्यादिसंस्थाना काश्मीरपुरवासिनी। योगनिद्रा महानिद्रा विनिद्रा राक्षसाश्रिता। सुवर्णदा महागङ्गा पञ्चाख्या पञ्चसंहतिः। सुप्रजाता सुवीरा च सुपोषा सुपतिः शिवा। सुगृहा रक्तबीजान्ता हतकन्दर्पजीविका। समुद्रव्योममध्यस्था समबिन्दुसमाश्रया। सौभाग्यरसजीवा तु सारा सारविवेकधृक्। त्रिवल्यादिसुपुष्टाङ्गा भारती भरताश्रिता। नादब्रह्ममयी विद्या ज्ञानब्रह्ममयी परा। ब्रह्मनाडी निरुक्तिश्च ब्रह्मकैवल्यसाधनम्। कालिकेयमहोदारवीर्यविक्रमरूपिणी। बडबाग्निशिखावक्त्रा महाकबलतर्पणा। महाभूता महादर्पा महासारा महाक्रतुः। पञ्चभूतमहाग्रासा पञ्चभूताधिदेवता। सर्वप्रमाणा सम्पत्तिः सर्वरोगप्रतिक्रिया। ब्रह्माण्डान्तर्बहिर्व्याप्ता विष्णुवक्षो विभूषिणी। शाङ्करी विधिवक्त्रस्था प्रवरावरहेतुकी। हेममाला शिखामाला त्रिशिखा पञ्चलोचना। सर्वागमसदाचारमर्यादा यातु भञ्जनी। पुण्यश्लोकप्रबन्धाढ्या सर्वान्तर्यामिरूपिणी। सामगानसमाराध्या श्रोत्रकर्णरसायनम्। जीवलोकैकजीवातुर्भद्रोदारविलोकना। तटित्कोटिलसत्कान्तिस्तरुणी हरिसुन्दरी। मीननेत्रा च सेन्द्राक्षी विशालाक्षी सुमङ्गला। सर्वमङ्गलसम्पन्ना साक्षान्मङ्गलदेवता। देहहृद्दीपिका दीप्तिचिह्मपापप्रणाशिनी। अद्धचन्द्रोल्लसद्धंस्रा यज्ञवाटी विलासिनी। महादुर्गा महोत्साहा महादेवबलोदया। डाकिनीट्या साकिनीट्या साकिनीट्या समस्तजुट्। निरङ्कुशा नाकिवन्द्या षडाधाराधिदेवता। भुवनज्ञानिनि श्रेणी भुवनाकारवल्लरी। शाश्वती शाश्वताकारा लोकानुग्रहकारिणी। सारसी मानसी हंसी हंसलोकप्रदायिनी। चिन्मुद्रालङ्कृतकरा कोटिसूर्यसमप्रभा। सुखप्राणिशिरोरेखा सददृष्टप्रदायिनी। सर्वसाङ्कर्यदोषघ्नी ग्रहोपद्रवनाशिनी। क्षुद्रजन्तुभयघ्नी च विषरोगादिभञ्जनी। सदा शान्ता सदा शुद्धा गृहच्छिद्रनिवारिणी। कलिदोषप्रशमनी कोलाहलपुरस्थिता। गौरी लाक्षणिकी मुख्या जगन्याकृतिवर्जिता। माया विद्या मूलभूता वासवी विष्णुचेतना। वादिनी वसुरूपा च वसुरत्नपरिच्छदा। छान्दसी चन्द्रहृदया मन्त्रस्वच्छन्दभैरवी। वनमाला वैजयन्ती पञ्चदिव्यायुधात्मिका। पीताम्बरमयी चञ्चत् कौस्तुभा हरिकामिनी। नित्या तथ्या रमा रामा रमणी मृत्युभञ्जनी। ज्येष्ठा काष्ठा धनिष्ठान्ता सराङ्गी निर्गुणप्रिया। मैत्रेया मित्रविन्दा च शेषशेषकलाशया। वाराणसीवासरता चायवर्तजनस्तुता। जगदुत्पत्तिसंस्थानसंहारत्रयकारणं त्वमम्ब विष्णु सर्वस्वं नमस्तेऽस्तु महेश्वरी। नमस्ते सर्वलोकानां जनन्यै पुण्यमूर्तये। सिद्धलक्ष्मीर्महाकाली महालक्ष्मी नमोऽस्तु ते। सद्यो जातादिपञ्चाग्निरूपा पञ्चकपञ्चकम् यन्त्रलक्ष्मीर्भवत्यादिराध्याध्ये ते नमो नमः। सृष्ट्यादिकारणाकारविदते दोषवच्चिते। जगल्लक्ष्मी जगन्मातर्विष्णुपत्नी नमोऽस्तु ते। नवकोटिमहाशक्ति समुपास्य पदाम्बुजे। कनत्सौवर्णरत्नाढ्ये सर्वाभरणभूषिते। अनन्तनित्यमहिषे प्रपञ्चेश्वरनायके। अत्युच्छ्रितपदान्तस्ते परमव्योमनायके। नाकपृष्ठगताराध्ये विष्णुलोकविलासिनि। वैकुण्ठराजमहिषे श्रीरङ्गनगराश्रिते। रङ्गनायके भूभृति कृष्णे वरदवल्लभे। कोटिब्रह्मादिसंसेव्ये कोटिरुद्रादिकीर्तिते। मातुलुङ्गमयं खेटं सौवर्णचषकं तथा। पद्मद्वयं पूर्णकुम्भं कीरं च वरदाभये। पाशमङ्कुशकं शङ्खं चक्रं शूलं कृपाणिकां। धनुर्बाणौ चाक्षमालां चिन्मुद्रामपि बिभ्रति। अष्टादशभुजे लक्ष्मीर्महाष्टादशपीठगे। भूमिनीलादिसंसेव्ये स्वामि चित्तानुवर्तिनि। पद्मे पद्मालये पद्मी पूर्णकुम्भाभिषेचिते। इन्दिरेन्देवराभाक्षी क्षीरसागरकन्यके। भार्गवित्वं स्वतन्त्रेच्छा वशीकृतजगत्पतिः। मङ्गलं मङ्गलानां त्वं देवतानां च देवता। त्वमुत्तमोत्तमानां च त्वं श्रेयः परमामृतं। धनधान्याभिवृद्धिश्च सार्वभौमः सुखोच्छ्रया। आन्दोलिकादिसौभाग्यं मत्ते भाति महोदयः। पुत्रपौत्राभिवृद्धिश्च विद्याभोगबलादिकम्। आयुरारोग्यसम्पत्तिरष्टैश्वर्यं त्वमेव हि। परमेश विभूतिश्च सूक्ष्मात् सूक्ष्मतरा गतिः। सदयापाङ्गसन्दत्ता ब्रह्मेन्द्रादिपदस्थितिः। अव्याहतमहाभाग्यं त्वमेवाक्षोभ्यविक्रमः। समन्वयश्च वेदानामविरोधस्त्वमेव हि। निःश्रेयःसपदप्राप्तिसाधनं फलमेव च। श्रीमन्त्रराजराज्ञी च श्रीविद्याक्षेमकारिणी। श्रीं बीजजपसन्तुष्टा ऐं ह्रीं श्रीं बीजपालिका। प्रपत्तिमार्गसुलभा विष्णुप्रथमकिङ्करी। क्लीङ्कारार्थसवित्री च सौमङ्गल्याधिदेवता। श्रीषोडशाक्षरी विद्या श्रीयन्त्रपुरवासिनी। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके। शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तु ते। पुनः पुनर्नमस्तेऽस्तु साष्टाङ्गमयुतं पुनः। सनत्कुमार उवाच। एवं स्तुता महालक्ष्मीर्ब्रह्मरुद्रादिभिः सुरैः। नमद्भिरार्तैर्धीनैश्च निःसत्त्वैर्भोगवच्चितैः। ज्येष्ठाजुष्टैश्च निःश्रीकैः संसारात् स्वपरायणैः। विष्णुपत्नी ददौ तेषां दर्शनं दृष्टितर्पणं। शरत्पूर्णेन्दुकोट्याभाधवलापाङ्गवीक्षणैः। सर्वान् सत्यसमाविष्टांश्चक्रे हृष्टावरं ददौ। महालक्ष्मीरुवाच। नाम्नां साष्टसहस्रं मे प्रमादाद्वापि यः सकृत्। कीर्तयेत्तत्कुले सत्यं वसाम्याचन्द्रतारकम्। किं पुनर्नियमाज्जप्तुर्मदेकशरण्यस्य च। मातृवत्सानुकम्पाहं पोषकी स्यामहर्निशं। मम नामस्तुवतां लोके दुर्लभं नास्ति चिन्तितं। मत्प्रसादेन सर्वेऽपि स्वस्वेष्टार्थमवाप्स्यत। लुप्तवैष्णवधर्मस्य मध्वतेष्ववकीर्णिनः। भक्तिप्रपत्तिहीनस्य वन्द्यो नाम्नां जपोऽपि मे। तस्मादवश्यं तैर्दोषैर्विहीनः पापवच्चितः। जपेत् साष्टसहस्रं मे नाम्नां प्रत्यमहादरात्। साक्षादलक्ष्मीपुत्रोऽपि दुर्भाग्योऽप्यलसोऽपि वा अप्रयत्नोऽपि मूढोऽपि विकलः पतितोऽपि च अवश्यं प्राप्नुयाद्भाग्यं मत्प्रसादेन केवलं स्पृहेयमचिरातेव वरदानाय जापिनः ददामि सर्वमिष्टार्थं लक्ष्मीति स्मरतां ध्रुवम्। सनत्कुमार उवाच इत्युक्त्वान्तर्धदे लक्ष्मीर्वैष्णवी भगवत्कला इष्टापूर्तं च सुकृतं भागधेयं च चिन्तितं स्वं स्वं स्थानं च भोगं च विजयं लेभिरे सुराः। तदेतत्प्रवदाम्यद्य लक्ष्मीनामसहस्रकं योगिनः पठत क्षिप्रं चिन्तितार्थानवाप्स्यत। गार्ग्य उवाच सनत्कुमार योगीन्द्रा इत्युक्त्वा स दयानिधिः अनुगृह्य ययौ क्षिप्रं तांश्च 12 योगिनः। तस्मादेतद्रहस्यं च गोप्यं जप्यं प्रयत्नतः अष्टम्यां च चतुर्दश्यां नवम्यां भृगुवासरे पौर्णमास्याम्यमायां च पर्वकाले विशेषतः जपेत्वा नित्यकार्येषु सर्वान् कामानवाप्नुयात्। इति श्रीस्कन्दपुराणे सनत्कुमारसंहितायां श्रीलक्ष्मीसहस्रनामस्तोत्रम्।